नमस्कार वैद्य समूह। मैं वैद्य मयूर सुराना पारायण की इस श्रृंखला में आप सभी का सहर्ष स्वागत करता हूँ। आज हम देखने जाएंगे निर्देश चतुष्क यानी कि चरक सूत्र स्थान अध्याय 9 से 12। इनका पठन हम आज करेंगे। उसके पूर्व राहत इंदौरी का एक शेर याद आता है। आईना गर्द गर्द कैसा है, रंग चेहरे का सर्द कैसा है। आईना गर्द गर्द कैसा है, रंग चेहरे का सर्द कैसा है। काम जब घुटनों से लिया ही नहीं तो फिर घुटनों में दर्द कैसा है। कहने का आशय यही है कि विश्व का हर एक प्राणी शारीरिक पीड़ा मानसिक पीड़ा से त्रस्त है। भगवान चरक ने चरक सूत्र स्थान 9वें अध्याय में ये बताया है कि मैत्री और करुणा ये वैद्य वृत्ति है। तो आइए मैत्री और करुणा के इस भाव से विश्व का हर एक जीव सुखी हो, उनकी सारी पीड़ाएं दूर हो, इस भावना के साथ आतुर रक्षा स्तोत्र का पठन करें। कृत्याणां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षा कर्म करिष्यामि ब्रह्मा तदनुमन्यताम्। नागा पिशाच गन्धर्वाः पितरो यक्षराक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्मात्याग्नन्तु तान् सदा। पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तु निवासाश्च पान्तु त्वान्ते नमस्कृताः। पान्तु त्वान्मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वा सर्वे च सागराः। अग्निरक्षतु ते जिह्वान् प्राणान् वायुस्तथैव च सोमो व्यानन् अपानं ते पर्जन्य अभिरक्षतु। प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलं चक्षु सूर्यदिशश्रोत्रे चन्द्रमा पातु ते मनः। नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव रेतस्वाप्यायन्त्यापो रोमाणि औषधयस्तथा। आकाशं खानिते पान्तु देहं तव वसुन्धरा वैश्वानरशिरः पातु विष्णुस्तव पराक्रमं पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवो। एता देहे विशेषेण तव नित्या हि देवताः एतस्त्वां सततं पान्तु दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि। अब हम पारायण की शुरुआत करने जा रहे हैं। तत्पूर्व मैं ये बता दूं कि पारायण में जहाँ तक हो सके आपको शुद्ध उच्चार करना ज़रूरी है, ताकि हम उन वाइब्रेशन से उन फ्रीक्वेंसी से कनेक्ट हो सके जिन वाइब्रेशन से जिन फ्रीक्वेंसी से महर्षियों ने वो बातें उस समय पर की थी। जो नए स्टूडेंट्स हैं फर्स्ट ईयर में सेकेंड ईयर या जिनको संस्कृत का ठीक से उच्चारण नहीं आता है, उन्हें घबराने की कोई ज़रूरत नहीं है। उनसे कोई उसमें गलती भी हो जाए उच्चारण में तो उसमें कोई बड़ी बात नहीं है, कोई दिक्कत वाली बात नहीं है। आपको जैसा आता है वैसा पढ़िए, पढ़ना ज़रूरी है। यू डिड नॉट बी अ परफेक्शनिस्ट। बहुत बार हम परफेक्शनिस्ट होने के फिराक में बहुत चीज़ें छोड़ देते हैं। जब परफेक्शनिस्ट हो जाएंगे तब हम पढ़ेंगे ऐसा सोचते हैं, तो वैसा करने की ज़रूरत नहीं है। पारायण में भाव शुद्धि ज़्यादा ज़रूरी है। तो सात्विकता आप में लाकर भक्ति भाव से उन शब्दों के ऊपर आपकी नज़र फेरनी है। आपकी जो वायु की उंगली है यानी कि तर्जनी, उसको घुमाते जाना है उन शब्दों के ऊपर और उत्कट भावना के साथ शब्दों का श्लोकों का उच्चारण करना है। तो आइए शुरुआत करते हैं। नवमो अध्यायः अथातः खुड्डाक चतुष्पादम् अध्यायं व्याख्यास्यामः इति अस्माः भगवान् अत्रेयः। विषद्रव्याणुपस्ताथा रोगी पादचतुष्टयं गुणवत्कारणं नेयं विकारव्युपशान्तये। विकारो धातु वैषम्यं साम्यं प्रकृतिरुच्यते सुखसौज्ञकम् आरोग्यं विकारो दुःखमेव च। चतुर्णां विषगादीनां शस्तानां धातुवैकृते प्रवृत्तिर्धातु साम्यार्था चिकित्सा इति अभिधीयते। श्रुते पर्यवदात्तत्वं बहुशो दृष्टकर्मता दाक्षं शौचमिति ज्ञेयं वैद्ये गुणश्चतुष्टयम्
बहुता तत्र योगत्वं मनेकविधकल्पना सम्पच्चेति चतुष्कोऽयं द्रव्याणां गुण उच्यते उपचारज्ञाता दाक्ष्यम् अनुरागश्च भर्तरि शौचं चैति चतुष्कोऽयं गुणः परिचरे जने स्मृतिर्निर्देशकारित्वमभिरुत्वम् अथापि च ज्ञापकत्वं च रोगाणाम् आतुरस्य गुणा स्मृताः कारणं षोडशगुणं सिद्धौ पादचतुष्टयं विज्ञाता शासिता योक्ता प्रधानं भीषगत्र तु पक्तौ हि कारणं पक्तुर्यथा पात्रे इन्धनानलाः विजेतुर्विजये भूमिश्च प्रहरणानि च आतुराद्यास्थिता सिद्धौ पादाः कारणसंज्ञिताः वैद्यस्याचिकित्सायां प्रधानं कारणं भिषक् मृद्दण्डचक्रसूत्राद्याः कुम्भकारादृते यथा नावहन्ति गुणं वैद्यादृते पादत्रयं तथा गन्धर्वपूरवनाशं यद्विकाराः सुदारुणाः यान्ति यच्चेतरे बुद्धिमाशु पायप्रतीक्षुणाः सति पादत्रये ज्ञाज्ञौ भिषजावत्र कारणं वरम् आत्मा हुतोऽग्नेन न चिकित्सा प्रवर्तिता पाणिचाराद्यथा चक्षुराज्ञानाद् भीतवत् नौर्मारुतवशेवाज्ञो भीषकचरति कर्मसु यदृच्छया समापन्नं मृतार्य निरतायुषं विषङ्गाङ्गिनि हन्त्याशु शतान्यनियतायुषां तस्मात् शास्त्रे अर्थविज्ञाने प्रवृत्तौ कर्मदर्शने विषक्चतुष्टये युक्तं प्राणाभिः सरयुच्यते हेतो लिङ्गे प्रशमने रोगाणां पुनर्भवे ज्ञानं चतुर्विधं यस्य स राजार्होऽभिषक्तमाः शस्त्रं शास्त्राणि सलिलं गुणदोषप्रवृत्तये पात्रापेक्षिण्यतः प्रज्ञां चिकित्सार्थं विशोधयेत् विद्यावितर्कविज्ञानं स्मृतिस्तत्परता क्रिया यस्यैते षड्गुणास्तस्य न साध्यम् अतिवर्तते विद्यामधिकर्मदृष्टिरभ्यासा सिद्धिराश्रयाः वैद्यशब्दम् अभिनिष्पत्तावलोक्येकम् अपि यताः यस्य तु एते गुणाः सर्वे सन्ति विद्यादया शुभाः स वैद्यशब्दं सद्वर्तम् अर्हन् प्राणिसुखप्रदाः शास्त्रं ज्योतिप्रकाशार्थं दर्शनं बुद्धिरात्मनाः ताभ्यां विषक्सुयुक्ताभ्यां चिकित्सन्ना अपराध्यति चिकित्सिते त्रयः पादा यस्माद् वैद्यव्यपाश्रयाः तस्मात् प्रयत्नम् आतिष्ठेत् भिषक्स्वगुणसम्पदि मैत्रिकारुण्यमार्तेषु शक्ये प्रीतिरुपेक्षणं प्रकृतिस्थेषु भूतेषु वैद्यवृत्तिश्चतुर्विधा तत्र श्लोकौ विसर्जितं चतुष्पादं पादश्चतुर्गुणाः विषप्रदानं पादेभ्यो यस्माद् वैद्यस्तु यद्गुणाः ज्ञानानि बुद्धिर्ब्राह्मी च विश्वजां या चतुर्विधा सर्वम् एतश्चतुष्पादे खुड्डाके सम्प्रकाशितम् इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने खुड्डाकचतुष्पादो नाम नवमो अध्यायः दशमो अध्यायः अथातो महाचतुष्पादमध्यायं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः चतुष्पादं षोडशकलं भेषजम् इति भेषजो भाषन्ते यत् उक्तं पूर्वाध्याये षोडशगुणमिति तद्भेषजं युक्तियुक्तम् अलम् आरोग्याय इति भगवान् पुनर्वसुरात्रेयः न इति मैत्रेयः किं कारणं दृश्यन्ते हि आतुराः केचिद् उपकरणवन्तश्च परिचारकसम्पन्नाश्च आत्मवन्तश्च कुशलैश्च भीषग्भिरनुष्ठिताः समुत्तिष्ठमाणाः तथा युक्ताश्च अपरे म्रियमाणाः तस्मात् भेषजम् अकिञ्चित्करं भवति तद्यथा श्वभ्रे सरसि च परसिक्तम् अल्पमोदकं नद्यां वा स्यन्दमानायां पांसुधाने वा पांसुमृष्टिः प्रकीर्णयति तथा परे दृश्यन्ते अनुपकरणाश्च परिचारकाश्च अनात्मवन्तश्च कुशलैश्च भिषग्भिरनुष्ठिताः समुत्तिष्ठमानाः तथा युक्ता म्रियमाणाश्च परे यतश्च प्रतिकुर्वन् सिद्ध्यति प्रतिकुर्वन् म्रियते अप्रतिकुर्वन् सिद्ध्यति अप्रतिकुर्वन् म्रियते ततश्चिन्त्यते भेषजम् अभेषजनाविष्टम् इति मैत्रेय मिथ्या चिन्तयत् इति आत्रेयः किं कारणं हि ये हि आतुराः षोडशगुणसमुदितेन अनेन भेषजेन उपपद्यमाना म्रियन्त इति उक्तं तद् अनुपपन्नं न हि भेषजसाध्यानां व्याधीनां भेषजम् अकारणं भवति ये पुनरातुराः केवलाद् भेषजादृते समुत्तिष्ठन्ते न तेषां सम्पूर्णभेषज उपपादनाय समुत्थानविशेषो नास्ति यथा हि पतितं पुरुषं समर्थम् उत्थानयोत्थापयन् पुरुषो बलमस्य उपोपाद्यात् स क्षिप्रतरं परिक्लिष्ट एव उत्तिष्ठेत् तद्वत् सम्पूर्ण भेषज उपलम्भादातुराः ये च आतुराः केवलाद् भेषजादपि म्रियन्ते न च सर्व एव ते भेषज उपपन्नाः समुत्थेरन् न हि सर्वे व्याधयो
भवन्ति उपायसाध्याः न च उपायसाध्यानां व्याधीनाम् अनुपायेन सिद्धिरस्ति न च असाध्यानां व्याधीनां भेषजसमुदायो अयमस्ति न हि अलं ज्ञानवान् भिषक् मुमूर्षुम् आतुरा उत्थापयतु परीक्षकारिणो हि कुशला भवन्ति यथा हि योगज्ञो अभ्यासनित्य विश्वासो धनुरादयेषु अस्य सन्नाति विप्रकृष्टे महति कायेन अपराधवान् भवति सम्पादयति चेष्टकार्यं तथा भिषक् स्वगुणसम्पन्नम् उपकरणवान् वीक्ष्य कर्मारभमाणाः साध्यरोगम् अनपराधाः सम्पादयेत् एव आतुरम् आरोग्येण तस्माद् न भेषजम् अभेषजनाविष्टं भवति। इदं क्षणः प्रत्यक्षं यदनातुरेण भेषजेन अनतुरं चिकित्सामः क्षाममक्षामेण कृशञ्च दुर्बलम् आप्यायामः स्थूलं मेदस्विनम् अपतर्पयामः शीतेन उष्णाभिभूतम् उपचारामः शीताभिभूतम् उष्णेन न्यूनान् धातून् पूरयामः व्यतिरिक्तान् ह्रास्यामः व्याधीन् मूलविपर्ययेण उपचरन्तः सम्यक् प्रकृतौ स्थापयामः तेषां नस्तथा कुर्वतामयं भेषजसमुदायः कान्ततमो भवन्ति चात्र साध्यासाध्यविभागज्ञो ज्ञानपूर्वं चिकित्सकाः काले चारवते कर्म यत्तत् साध्यति ध्रुवम् अर्थविद्यायशोहानिम् उपक्रोशम् असङ्ग्रहं प्राप्नुयात् नियतं वैद्यो यो साध्यं समुपाचरेत् सुखसाध्यं मतं साध्यं कृच्छ्रसाध्यम् अथापि च द्विविधं चापि असाध्यं स्याद्याप्यं यच्च अनुपक्रमं साध्यानां त्रिविधश्च अल्पं मध्यम उत्कृष्टतमां प्रति विकल्पो न तो असाध्यानां नियतानां विकल्पना हेतवः पूर्वरूपाणि रूपाणि अल्पानि यस्य च न च तुल्यगुणो दूष्यो न दोषाः प्रकृतिर्भवेत् न च कालगुणस्तुल्यो न देशो दुरुपक्रमाः गतिरेका नवत्वञ्च रोगस्य उपद्रवो न च दोषस्वेकाः समुत्पत्तौ देहाः सर्वौषधक्षमाः चतुष्पादोपपत्तिश्च सुखसाध्यस्य लक्षणं निमित्तपूर्वरूपाणां रूपाणां मध्यमे बले कालप्रकृतिदुष्याणां सामान्य अन्यतमस्य च गर्भिणी वृद्धबालानां नात्योपद्रवपीडितं शस्त्रक्षाराग्निकृत्यानाम् अनवं कृच्छ्रदेशजं विद्यादेकपथं रोगं न अतिपूर्णचतुष्पदं द्विपथं नति कालं वा कृच्छ्रसाध्यं द्विदोषजम् शेषद्वाद आयुषु याप्यम् असाध्यं पथ्यसेवया लब्धाल्पसुखम् अल्पेन हेतूनाशु प्रवर्तकं गम्भीरं बहुधातुस्थं मर्मसन्धिसमाश्रितं नित्यानुशायिनं रोगं दीर्घकालम् अवस्थितं विद्याद्विदोषजं तद्वत् प्रत्याख्येयं त्रिदोषजं क्रियापथम् अतिक्रान्तं सर्वमार्गानुसारिणम् औत्सुक्यारतिसम्मोहकरम् इन्द्रियनाशनं दुर्बलस्य सुसंवृद्धं व्याधिं सारिष्टमेव च विषजा प्राक् परीक्षेवं विकाराणां स्वलक्षणं पश्चात्कर्मसमारम्भा कार्यसाध्येषु धीमता साध्यासाध्यविभागज्ञो यसम्यक् प्रतिपत्तिमान् न स मैत्रेयतुल्यानां मिथ्याबुद्धिं प्रकल्पयेत्। तत्र श्लोकौ इह औषधं पादगुणाः प्रभवो भेषजाश्रयाः आत्रेयमैत्रेयमिति मतिद्वैविध्यनिश्चयाः चतुर्विधविकल्पाश्रव्याधया स्वस्वलक्षणाः उक्तामः चतुष्पादे येषु अयत्तं भिषग्जितम् इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने महाचतुष्पादो नाम दशमोऽध्यायः। एकादशोऽध्यायः अथातस्त्रिश्रेष्ण्यम् अध्यायं व्याख्यास्यामः इत्यस्माः भगवानात्रेयः इह खलु पुरुषेण उपहतसत्त्वबुद्धिपौरुषपराक्रमेण हितमिह चामुष्मिश्रलोके समुपश्यता त्रिश्रेष्णाः पर्येष्टव्या भवन्ति तद्यथा प्राणेषणा धनेषणा परलोकेषणेति। आसां तु खलु एषणानां प्राणेषणां तावत् पूर्वतरम् आपद्येत कस्मात् प्राणपरित्यागे हि सर्वत्यागाः तस्य अनुपालनं स्वस्थस्य स्वस्थवृत्तानुवृत्तिः आतुरस्य विकारप्रशमने अप्रमादाः तद् उभयम् एतदुक्तं वक्ष्यते च तद्यथोक्तम् अनुवर्तमानाः प्राणान् अनुपालनात् दीर्घमायुरवाप्नोति इति प्रथमेषणा व्याख्याता भवति। अथ द्वितीयां धनेषणाम् आपद्येत प्राणेभ्यो हि अनन्तरं धनमेव पर्येष्टव्यं भवति न हि यथा पापात् पापियो अस्ति यद् अनुपकरणस्य दीर्घमायुः तस्मात् उपकरणानि पर्येष्टुं यतेत् तत्र उपकरणोपाय अनुव्याख्यास्यामः तद्यथा कृषि पाशुपाल्य वाणिज्य राजोपसेवादीनि यानि च अन्यानि अपि सतां विगर्हितानि कर्माणि वृत्तिपुष्टिकराणि विद्यात् अन्तर्भवेत् कर्तुः तथा कुर्वन् दीर्घजीवितं
प्रत्यनवम् अतः पुरुषो भवति इति द्वितीया धनेषणा व्याख्याता भवति। अथ तृतीयां परलोकेषणामापद्येत संशयश्च अत्र कथं भविष्याम इत्यश्च्युता न वेति कुतः पुनः संशय इति उच्यते। सन्ति हि एके प्रत्यक्षपराः परोक्षत्यात् पुनर्भवस्य नास्तिक्यमाश्रिताः सन्ति च आगमप्रत्ययादेव पुनर्भवम् इच्छन्ति श्रुतिभेदाच्च। मातरं पितरं च एके मन्यन्ते जन्मकारणं स्वभावं परनिर्माणं यदृच्छां चापरे जनाः इति। अतः संशयः किं नु खल्वस्ति पुनर्भवो न वेति। तत्र बुद्धिमानास्तिक्यबुद्धिं जय्या चिकित्सां च कस्मात् प्रत्यक्षं हि अल्पम् अनल्पम् अप्रत्यक्षम् अस्ति। यद् आगम अनुमान युक्तिरुपलभ्यते यैः एव तावदिन्द्रियैः प्रत्यक्षम् उपलभ्यते तानि एव सन्ति च अप्रत्यक्षाणि। सतां च रूपाणाम् अतिसन्निकर्षात् अतिविप्रकर्षात् आवरणात् करणदौर्बल्यात् मनोन अवस्थानात् समान अभिहाराद् अभिभवाद् अतिसूक्ष्माच्च प्रत्यक्षानुपलब्धिः। तस्मात् परीक्षितम् एतद् उच्यते प्रत्यक्षम् एव अस्ति न अन्यद् अस्ति इति। श्रुतयश्चेतां न कारणं युक्तिविरोधात्। आत्मा मातुः पितुर्वा यः सो अपत्यं यदि सञ्चरेत् द्विविधं सञ्चरेदात्मा सर्वो वा अवयवेन वा सर्वश्चेत सञ्चरेत् मातुः पितुर्वा मरणं भवेत् निरन्तरं न अवयवाः कश्चित् सूक्ष्मस्य चात्मनः। बुद्धिर्मनश्च निर्णीते यथैवात्मा तथैव च येषां च येषां मतिस्तेषां योर्निर्णास्ति चतुर्विधा। विद्यात् स्वाभाविकं षण्णां धातूनां यत्स्वलक्षणं संयोगे च वियोगे च तेषां कर्मैव कारणम्। अनादेश्चेतनाधातोर्नश्यते परनिर्मिता हि पर आत्मा स चेदतुरिष्टो अस्तु परनिर्मितिः। न परीक्षा न परीक्षन्न कर्ता कारणन्न च न देवा न ऋषयः सिद्धा कर्म कर्मफलन्न च। नास्तिकस्यास्ति नैव आत्मा यदृच्छा उपहतात्मनः पातकेभ्यः परं चेतत् पातकं नास्तिकग्रहाः। तस्मात् मतिं विमुच्येत आममार्गप्रसुतां बुधाः सतां बुद्धिप्रदीपेन पश्येत् सर्वं यथा तथं। द्विविधम् एव खलु सर्वं सच्चासच्च तस्य चतुर्विधा परीक्षा आप्तोपदेशः प्रत्यक्षम् अनुमानं युक्तिश्च इति। आप्तास्तावत् रजस्तमोभ्यां निर्मुक्तास्तपोज्ञानबलेन येषां त्रिकालम् अमलं ज्ञानम् अव्याहतं सदा आप्ताः शिष्टा विबुद्धास्ते तेषां वाक्यम् असंशयं सत्यं वक्षयन्ति ते कस्माद् असत्यं निरजस्तमाः। आत्मेन्द्रियमनोर्थानां सन्निकर्षात् प्रवर्तते व्यक्ता तदात्वेया बुद्धिः प्रत्यक्षं सा निरुच्यते। प्रत्यक्षपूर्वं त्रिविधं त्रिकालं च अनुमीयते वह्निर्निगूढो धूमेन मैथुनं गर्भदर्शनात् एवं व्यवस्यन्तेतं बीजात् फलमानागतं दृष्ट्वा बीजात् फलं जातम् इहेव सदृशं बुधाः। जलकर्षण बीजऋतु संयोगात् सस्यसम्भवाः युक्तिषधातु संयोगात् गर्भाणां सम्भवस्तथा मध्यमन्थन मंथान संयोगाद अग्निसंभवः युक्तियुक्ता चतुष्पाद संपाद्यादि निबर्हणि। बुद्धि पश्यति या भावान् बहुकारणयोगजान् युक्तिस्त्रिकाला साधनेया त्रिवर्गा साध्यते यथा। एषा परीक्षा नस्तन्या यया सर्वं परीक्षते परीक्षं सत्सच्चैवं यथा चास्ति पुनर्भवाः। तत्र आप्तगमस्तावद् वेदाः यश्च अन्योऽपि कश्चित् वेदार्थाद् विपरीतः परीक्षकैः प्रणीताः शिष्टानुमतो लोकानुग्रहप्रवृत्ताः शास्त्रवादाः स च आप्तागमाः। आप्तागमात् उपलभ्यतेतादनत् पोयज्ञ सत्याहिंसा ब्रह्मचर्याण अभ्युदय निःश्रेयसकराणि इति। न च अनतिवृत्त सत्वदोषाणां दोषैः अपुनर्भवो धर्मद्वारेषुपदिश्यस्ते। धर्मद्वार वहितैश्च व्यपगत भयरागद्वेष लोभमोह मानेर ब्रह्म परेराप्तैः कर्मभित् अनुपहत सत्वबुद्धि प्रचारैः पूर्वैः पूर्वतरैर् महर्षिभिर् दिव्यचक्षुभिर् दृष्टोपदिष्टाः पुनर्भव इति व्यवस्येद। एवं प्रत्यक्षम् अपि च उपलभ्यते मातापित्रोर्विसदृशा न अपत्यानि तुल्यसंभवानां वर्णस्वरकृति सत्वबुद्धि भाग्यविशेषाः प्रवर अवरकुलजन्म दास्यैश्वर्यं सुखासुखम् आयुः आयुषो वैषम्यम् इह कृतस्यावाप्तिः अशिक्षितानां च रुदित
स्तनपान आहारसन्नासादीनां प्रवृत्तिः लक्षणोत्पत्तिः कर्मसादृश्ये फलविशेषः मेधा क्वचित् कर्मण्यमेधा जातिस्मरणम् इह आगमनं मितश्च्युतानाम् इति समदर्शने प्रियाप्रियत्वम् अत एवान अनुमीयते यत् स्वकृतं परिहार्यम् अविनाशी पौरोदेहिकं दैवसंज्ञकम् आनुबन्धिकं कर्म तस्य एतत् फलम् एतश्चान्यद् भविष्यति इति फलाद् बीजम् अनुमीयते फलं च बीजात् युक्तिश्च एषा षड्धातु समुदयाद् गर्भजन्म कर्तुकरणसंयोगात् क्रिया कृतस्य कर्मणः फलं नाकृतस्य नाङ्कुरोत्पत्तिर्बीजात् कर्मसदृशं फलं न अन्यस्माद् विजाडन्यस्य उत्पत्तिः इति युक्तिः एवं प्रमाणैश्चतुर्भिरुपदिश्यते पुनर्भवे धर्मद्वारेषु एव धीयते तद्यथा गुरुशुश्रूषायाम् अध्ययने व्रतचर्यायां दारक्रियायाम् अपत्य उत्पादने भृत्यभरणे अतिथिपूजायां दाने अणविद्यायां तपस्य अनसूयायां देहवाक्मानसे कर्मण्यक्लिष्टे देह इन्द्रिय मनोरथ बुद्ध्या आत्मपरीक्षायां मनस्समाधाव इति यानि चान्यानि एवं विविधानि कर्माणि सतां विगर्हितानि स्वर्ग्यानि वृत्तिपुष्टिकराणि वेद्यात् अन्यैर्भेत् कर्तुं तथा कुर्वन्निह च एव यशो लभते प्रेत्य च स्वर्गम् इति तृतीया परलोकेश्वरा व्याख्याता भवति। अथ खलु त्रयोपस्तम्भाः त्रिविधं बलं त्रीणि आयतनानि त्रयो रोगाः त्रयो रोगमार्गाः त्रिविधा भिषजः त्रिविधम् औषधम् इति त्रय उपस्तम्भा इति आहारः स्वप्नो ब्रह्मचर्यम् इति एभिस्त्रिभिर्युक्तियुक्तैः उपस्तम्भैः शरीरं बलवर्ण उपचय उपचितम् अनुवर्तते यावद् आयुः संस्कारात् संस्कारम् अहितम् अनुपसेवमानस्य य एव उपदेक्ष्यते। त्रिविधं बलमिति सहजं कालजं युक्तिकृतं च सहजं यच्छरीरसत्वयोः प्राकृतं कालकृतं ऋतुविभागजं वयकृतं च युक्तिकृतं पुनस्तद्य आहारचेष्टा योगजम् त्रीणि आयतनानि इति अर्थानां कर्मणः कालस्य च अतियोगायोग मिथ्यायोगः तत्र अतिप्रभावतां दृश्याणाम् अतिमात्रं दर्शनम् अतियोगः सर्वशो अदर्शनम् अयोगः अतिश्लिष्टातिविप्रकृष्टरौद्र भैरवात् भूतदिष्ट विभत्सन विकृत वित्रासनादिरूपदर्शनं मिथ्यायोगः तथा अतिमात्रस्त नितपट होत्कृष्टादीनां शब्दानाम् अतिमात्रं श्रवणम् अतियोगः सर्वशो अश्रवणं योगः परुषेष्ट विनाश उपघात प्रदर्शन भीषणादि शब्दश्रवणं मिथ्यायोगः तथा अतितीक्ष्ण उग्र अभिषन्दीनां गन्धानाम् अतिमात्रं घ्राणमतियोगः सर्वशो अघ्राणम् अयोगः पुतिद्विष्टा अमेद्य क्लिन्न विष पवन कुणप गन्धादिघ्राणं मिथ्यायोगः तथा रसानाम् अत्यादानम् इति अयोगः सर्वशो अनादानम् अयोगः मिथ्यायोगो राशिवर्जेषु आहार विधि विशेषयतनेषु उपदेक्ष्यते तथा अतिशीतोष्णानां स्पृश्याणां स्नानाभ्यङ्ग उत्सादनादीनां च अति उपसेवनम् अतियोगः सर्वशो अनुपसेवनम् अयोगः स्नानादीनां शीतोष्णादीनां च स्पृश्यानाम् अणुपूर्व्यापसेवनं विषमस्थानाभिघात शुचीभूत संस्पर्शादयश्चरिति मिथ्यायोगः तत्र एकं स्पर्शनेन्द्रियाणाम् इन्द्रियव्यापकं चेतः समवायी स्पर्शनव्याप्तेरव्यापकम् अपि च चेतः तस्मात् सर्वेन्द्रियाणां व्यापकस्पर्शकृतो यो भावविशेषः सोऽयम् अनुपशयात् पञ्चविधस्त्रिविध विकल्पो भवति असात्म्येन्द्रियार्थसंयोगः सात्म्यार्थो हि उपशयार्थः कर्म वाक्मन शरीर प्रवृत्तिः तत्र वाक्मन शरीरातिप्रवृत्तिरतियोगः सर्वशो अप्रवृत्तिरयोगः वेगधारण उदीरण विषम स्खलन पतनांग प्रणिधानांगा प्रदूषण प्रहार मर्दन प्राणोपरोधं संक्लेशनादि शारीरो मिथ्यायोगः सूचक अनुत काल कलह प्रिया बद्धानुपचार परुषवचनादिर वाग् मिथ्यायोगः भयशोक क्रोध लोभ मोह मान ईर्ष्या मिथ्यादर्शनादिर्मानसो मिथ्यायोगः संग्रहेण च अति योगा योगवर्जं कर्म वाक्मन शरीर
रजम अहितम अनुपदिष्टम यतच्च मिथ्या योगम विद्यात् इति त्रिविध विकल्पम त्रिविधम एव कर्म प्रज्ञा अपराध इति व्यवस्थेत। शीत उष्ण वर्षलक्षणाः पुनर्हेमंत ग्रीष्मवर्षाः संवत्सराः सकालाः तत्र अतिमात्रस्वलक्षणाः कालाः कालातियोगाः हीनस्वलक्षणाः कालायोगाः यथा स्वलक्षण विपरीतलक्षणस्तु कालमिथ्यायोगाः कालः पुनः परिणाम उच्यते इति असात्म्येन्द्रियार्थसंयोगाः प्रज्ञापराधाः परिणामश्च इति त्रयस्त्रिविधविकल्पा हेतवो विकाराणां समयोगयुक्तास्तु प्रकृतिहेतवो भवन्ति। सर्वेषामेव भावानां भावाभावौ नान्तरेण योगायोग अतियोगमिथ्यायोगान् समुपलभ्यते यथा स्वयुक्तस्यपेक्षणौ हि भावाभावौ। त्रयो रोगा इति निजागन्तुमानसाः तत्र निजाः शारीरदोषसमुत्थाः आगन्तुर्भूतविषवायवग्नि संप्रहारादिसमुत्थाः मानसाः पुनरिष्टस्य लाभालाभाच्च अनिष्टस्य उपजायते। तत्र बुद्धिमता मानसव्याधिपरितेन अपि सता बुद्ध्या हिताहितम् अवेक्षावेक्ष्य धर्मार्थकामनाम इहतानाम् अनुपसेवने हितानां च उपसेवने प्रयितव्यं न हि अन्तरेण लोके त्रयम् एतत् मानसं किञ्चित् निष्पद्यते सुखं वा दुःखं वा तस्मात् एतच्चानुष्ठेयं तद्विद्यानां च उपसेवने प्रयतितव्यम् आत्मदेशकुलकालबलशक्तिज्ञाने यथावच्च इति भवति चात्र मानसं प्रति भैषज्यं त्रिवर्गस्य अनववेक्षणं तद्विद्यसेवा विज्ञानम् आत्मादीनां च सर्वशाः। त्रयो रोगमार्गा इति शाखा मर्मास्ति संदयः कोष्ठश्च तत्र शाखा रक्तादयो धात्वस्त्वक्च स बाह्यो रोगमार्गः मर्माणि पुनर्बस्ति हृदय मूर्धादीनि अस्ति संदयो अस्ति संयोगास्तत्र उपनिबद्धाश्च स्नायुकण्डराः स मध्यमो रोगमार्गः कोष्ठः पुनरुच्यते महास्रोतः शरीरमध्यं महानिम्नम् आमपक्वाशयश्च इति पर्यायशब्देस्तन्त्रे स रोगमार्ग आभ्यन्तरः तत्र गण्डपीडका अलजी अपची चर्मकील अधिमांस मशककुष्ठव्यङ्गादयो विकारा बहिर्मार्गजाश्च विसर्पश्वयतु गुल्म अर्शविद्रध्यादयः शाखानुसारिणो भवन्ति रोगाः पक्षवद ग्रह अपतानक अर्दित शोषराज्यक्ष्मा अस्थिसन्धि शूल गुदभ्रंशादयः शिरोरुद्बस्तिरोगादयश्च मध्यम मार्गानुसारिणो भवन्ति रोगाः ज्वर अतिसार छर्दि अलसक विसूचिका कास श्वास हिक्का अनाह उदर प्लीहादयो अंतर्मार्गजाश्च विसर्पश्वयतु गुल्मार्श विद्रध्यादयः कोष्ठानुसारिणो भवन्ति रोगाः त्रिविधो भिषज इति भिषक छद्मच्चराः सन्ति एके सिद्धसाधिताः सन्ति वैद्यगुणे युक्तास्त्रिविधा भिषजो भुवि वैद्य भाण्डौषधैः पुस्तैः पल्लवेर अवलोकनैः लभन्ते ये भिषक शब्दम् अज्ञास्ते प्रतिरूपकाः श्रीयशोज्ञानसिद्धानां व्यपदेशात् द्विधा वैद्यशब्दं लभन्ते ये ज्ञेयास्ते सिद्धसाधिताः प्रयोगज्ञानविज्ञानसिद्धिसिद्धाः सुखप्रदाः जीविताभिसरस्ते स्युर्वैद्यत्वं तेषु अवस्थितम् इति त्रिविधम् औषधम् इति दैवव्यपाश्रयं युक्तिव्यपाश्रयं सत्त्वावजयश्च तत्र दैवव्यपाश्रयं मंत्र औषधि मणिमंगल बलि उपहार होम नियम प्रायश्चित उपवास स्वस्त्ययन प्रणिपातगमनादि युक्तिव्यपाश्रयं पुनराहार औषधद्रव्याणां योजना सत्त्वावजयः पुनरअहितेभ्यो अर्थेभ्यो मनोनिग्रहाः शरीरदोषो प्रकोपे खलु शरीरम् एवाश्रित्य प्रायस्त्रिविधम् औषधम् इच्छन्ति अन्तःपरिमार्जनं बहिःपरिमार्जनं शस्त्रप्रणिधानं चैति तत्र अन्तःपरिमार्जनं यद् अन्तः शरीरम् अनुप्रविश्य औषधम् आहारजातव्याधीन् प्रमार्ष्टि यत् पुनर्बहिस्पर्शम् आश्रित्य अभ्यङ्गस्वेद प्रदेह परिषेक उन्मर्दनाद्यैः आमयान् प्रमार्ष्टि तद्बहिःपरिमार्जनं शस्त्रप्रणिधानं पुनश्छेदन भेदन व्यदन दारण लेखन उत्पाटन प्रच्छन सीवन एषण क्षारजलौकश्च इति भवन्ति चात्र प्राज्ञो रोगे समुत्पन्ने बाह्येन अभ्यन्तरेण वा कर्मणा लभते शर्म शस्त्रोपक्रमेण वा बालस्तु खलु मोहाद्वा प्रमादद्वा न बुध्यते उत्पद्यमानं प्रथमं रोगं शत्रुम् इव अवबुधाः अनुर्हि प्रथमं भूत्वा रोगा पश्चात् विवर्धते स जातमूलम् उष्णाति बलम् आयुश्च दुर्मतेः न मूढो लभते संज्ञां तावत् यावत् न पीड्यते पीडितस्तु मतिं पश्चात् कुरुते व्याधिनिग्रहे अथ पुत्रांश दारांश ज्ञातींश्च आयुः भाष्यते सर्वस्वेनापि मे कश्चित् भीषगाणीयताम् इति तथाविधं च शक्तो दुर्बलं व्याधिपीडितं कृशं क्षीणेन्द्रियं दीनं परित्रातुं गतायुषं सत्रातारमणासाद्य बालस्य त्यजति जीवितं गोधा
लांगूल बद्धो वा कृष्यमाणा बलीयसा तस्मात् प्रागेव रोगेभ्यो रोगेषु तरुणेषु वा भेषजैः प्रतिकुर्वीत य इच्छेत् सुखम् आत्मनः। तत्र श्लोको एषणाः समुपस्तम्भा बलं कारणम् आमयाः त्रिसृष्णीय मार्गाश्च भेषजानि च त्रित्वेन अष्टौ समुद्दिष्टाः कृष्णात्रेण धीमता भावा भावेषु असक्तेन येषु सर्वं प्रतिष्ठितम् इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने त्रिश्रेष्णियो नाम 11 द्वादशोऽध्यायः अथातो वातकलाकलीयम् अध्यायं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः वातकलाकलाज्ञानम् अधिकृत्य परस्परमतानि जिज्ञासमानाः समुपविश्य महर्षयः प्रपुच्छरन्योन्यं किं गुणो वायुः किमस्य प्रकोपनम् उपशमनानि वास्यकानि कथं च एनम् असङ्घातवन्तम् अनवस्थितम् अनासाद्यं प्रकोपनं प्रशमनानि प्रकोपयन्ति प्रशमयन्ति वा कानि चस्य कुपिताकुपितस्य शरीर अशरीरचरस्य शरीरेषु चरतः कर्माणि बहिःशरीरेभ्यो वैति। अत्र उवाच कुशाः सांकृत्यायणाः रुक्षलघुशीतदारुणखरविशदाः षडीमे वातगुणा भवन्ति। तच्छ्रुत्वा वाक्यं कुमारशिराभरद्वाज उवाच एवम् एतद्यथा भगवान् आह एत एव वातगुणा भवन्ति स तु एवं गुणैः एवं द्रव्यैः एवं प्रभावैश्च कर्मभिरभ्यस्यमानैः वायुः प्रकोपम् आपद्यते समानगुणाभ्यासो हि धातूनां वृद्धिकारणम् इति। तच्छ्रुत्वा वाक्यं काङ्कायनो बाल्यग्भिषक उवाच एवम् एतद्यथा भगवान् आह एतानि एव वातप्रकोपनानि भवन्ति अतो विपरीतानि वातस्य प्रशमनानि भवन्ति प्रकोपणविपर्ययो हि धातूनां प्रशमकारणम् इति। तच्छ्रुत्वा वाक्यं बडेशो धामार्गव उवाच एवम् एतद्यथा भगवान् आह एतानि एव वातप्रकोपप्रशमनानि भवन्ति यथा हि एनम् असङ्घातम् अनवस्थितम् अनासाद्य प्रकोपन प्रशमनानि प्रकोपयन्ति प्रशम्यन्ति वा तथा व्याख्यास्यामः वातप्रकोपनानि खलु रुक्षलघु शीत दारुणखर विशद शुशिरकराणि शरीराणां तथा विदेषु शरीरेषु वायुराश्रयं गत्वा आप्यायमानाः प्रकोपमापद्यते वातप्रशमनानि पुनः स्निग्ध गुरु उष्ण श्लक्ष्ण मृदु पिच्छील लङ्घनकराणि शरीराणां तथा विदेषु शरीरेषु वायुः असंजमानश्चरन् प्रशान्तिम् आपद्यते। तच्छ्रुत्वा बडीशवचनं वितथं ऋषि गणैः अनुमत उवाच वायुर्विदो राजर्षिः एवम् एतत् सर्वम् अनपवादं यथा भगवान् आह यानि तु खलु वायोः कुपिताकुपितस्य शरीर अशरीरचरस्य शरीरेषु चरतः कर्माणि बहिःशरीरेभ्यो वा भवन्ति तेषाम् अवयवान् प्रत्यक्ष अनुमान उपदेशैः साधयित्वा नमस्कृत्य वायवे यथाशक्ति प्रवक्ष्यामः। वायुतन्त्रयन्त्रधराः प्राण उदान समान व्यानपनात्मा प्रवर्तकचेष्टानाम् उच्च अवचानां नियंता प्रणेता च मनसा सर्वेन्द्रियाणाम् उद्योजकाः सर्वेन्द्रियार्थानाम् अभिभोरा सर्वशरीरधातुव्यूहकराः सन्धानकराः शरीरस्य प्रवर्तको वाचाः प्रकृतिः स्पर्शशब्दयोः श्रोत्रस्पर्शनयोर्मूलं हर्षोत्साहयोनिः समीरणो अग्निः दोषसंशोषणाः क्षिप्ता बहिर्मलानां स्थूलानुस्रोतसां भेत्ता कर्ता गर्भाकृतीनाम् आयुषो अनुवृत्ति प्रत्ययभूतो भवस्य कुपिताः कुपितस्तु खलु शरीरे शरीरं नानाविधैः विकारैः उपतपति बलवर्णसुखायुषाम् उपघाताय मनोव्याहर्षयति सर्वेन्द्रियाणि उपहन्ति विनिहन्ति गर्भान् विकृतिम् आपादयति अतीतकालं वा धारयति भयशोकमोहदैन्यातिप्रलापान् जनयति प्राणांशोपरणद्धि प्रकृतिभूतस्य खलु अस्य लोके चरतः कर्माणि भवन्ति तद्यथा धरणिधारणं ज्वलन उज्ज्वालनम् आदित्यचन्द्र नक्षत्रग्रह गणानां सन्तानगतिविविधानां सृष्टिश्च मेघानाम् अपां विसर्गाः प्रवर्तनं स्रोतसां पुष्पफलानां च अभिनिर्वर्तनम् उद्भेदनं च औद्भिदानां ऋतूनां प्रविभागाः विभागो धातूनां धातुमानसंस्थानव्यक्तिः बीजाभिसंस्काराः शस्याभिवर्धनं विक्लेदोपशोषणे अवैकारिकविकारश्चैति प्रकुपितस्य खलु अस्य लोकेषु चरतः कर्माणिमानि इति भवन्ति तद्यथा शिखरावमथनम् उन्मथनं मनोकहाणम् उत्पीडनं सागराणाम् उद्वर्तनं सरसां प्रतिसरणम् आपगाणाम् आकम्पनं च भूमेः आधमनम् अम्बुदानां निहार निर्बाध उपांशु सिकतां मत्स्य भिकोर गक्षार रुधिर अश्म
आश्वनिर्विसर्गाः व्यापादनं च षण्णां ऋतूनां सस्यानाम् असङ्घाताः भूतानां च उपसर्गाः भावानां च अभावकारणं चतुर्युगान्तकारणं मेघसूर्या अनल अनिलानां विसर्गाः स हि भगवान् प्रभवश्चाव्ययश्च भूतानां भावाभावकराः सुखासुखयोर् विधाता मृत्युः यमः नियन्ता प्रजापतिः अदितिः विश्वकर्मा विश्वरूपः सर्वगः सर्वतन्त्राणां विधाता भावानाम् अणुः विभुः विष्णुः क्रान्ता लोकानां वायुरेव भगवान् इति। तच्छ्रुत्वा वायुर्विदोवाच मरीचिरुवाच यद्यपि एवम् एतत् किमर्थस्यास्य वचने विज्ञाने वा सामर्थ्यमस्ति भिषक्विद्यायाम् अधिकृत्येयं कथा प्रवृत्त इति। वायुर्विद उवाच भिषक्पवनम् अतिबलम् अतिपरुषम् अतिशीघ्रकारिणम् अत्यैकं च एनन् अनुशिम्येत् सहसा प्रकुपितम् अतिप्रयतः कथम् अग्रेभिरक्षितुम् अभिधास्यति प्राग एव एनम् अत्ययभयात् वायोर्यथा यथा स्तुतिरपि भवति आरोग्याय बलवर्णविवृद्धये वर्चस्वित्ववायोपचायाय ज्ञानोपपत्तये परम आयु प्रकर्षाय चैति। मरीचिरुवाच अग्निरेव शरीरे पित्तान्तर्गतः कुपिता शुभाशुभानि करोति तद्यथा पक्तिम् अपक्तिं दर्शनम् अदर्शनं मात्रामात्रत्वम् ऊष्मणाः प्रकृतिविकृतिर्वर्णौ शौर्यं भयं क्रोधं हर्षं मोहं प्रसादम् इति एवमादीनि चापराणि द्वन्द्वानि इति। तच्छ्रुत्वा मरीचिवचः काप्य उवाच सोम एव शरीरे श्लेष्मान्तर्गतः कुपिता शुभाशुभानि करोति तद्यथा दार्ढ्यं शैथिल्यम् उपचयं कार्श्यम् उत्साहम् आलस्यं वृषतां क्लीबतां ज्ञानम् अज्ञानं बुद्धिमोहम् एवादीनि च अपराणि द्वन्द्वानम् इति। तच्छ्रुत्वा काप्यवचो भगवान् पुनर्वसुरात्रेय उवाच सर्व एव भवन्तः सम्यक् आहुः अन्यत्रेकान्तिकवचनात् सर्व एव खलु वातपित्तश्लेष्माणाः प्रकृतिभूताः पुरुषं व्यापन्नेन्द्रियं बलवर्णसुखोपपन्नम् आयुषा महतुत्पादयन्ति सम्यक् एवाचरिता धर्मार्थकामा इव निःश्रेयसेन महता पुरुषम् इह चामुष्मिंश्रलोके विकृतास्त्वेन महता विपर्ययेण उपपादयन्ति ऋतवस्त्रया इव विकृतिम् आपद्या लोकम् आशुभेन उपघातकाल इति। तदृशया सर्व एवाणुमेनिरे वचनमात्रेयस्य भगवतो अभिनन्दुश्च इति भवति चात्र तदात्रेयवचः श्रुत्वा सर्व एवानुमेनिरे ऋषयो अभिनन्दुश्च यथेन्द्रवचनं सुराः। तत्र श्लोकौ गुणाः षड्विविधो हेतुर्विविधं कर्म यत्पुनः वायोश्चतुर्विधं कर्म पृथक् च कफपित्तयोः महर्षिणां मतिर्या या पुनर्वसुमतिश्चया कलाकलिये वातस्य तत्सर्वं सम्प्रकाशितम् इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने वातकलाकलियो नाम 12 समाप्ताः इति निर्देशचतुष्काः। आत्मरक्षास्तोत्रम् कृत्यानां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तद् अनुमन्यतां नागापिशाचगन्धर्वाः पितरो यक्षराक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माद्याग्नन्तु तान् सदा पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तुनिवासाश्च पान्तु त्वान्ते नमस्कृताः पान्तु त्वान्मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वा सर्वे च सागराः अग्निरक्षतु ते जिह्वा प्राणान् वायुस्तथैव च सोमो व्यानन् अपानन्ते पर्जन्य अभिरक्षतु प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलं चक्षु सूर्यदिशश्रुते चन्द्रमा पातु ते मनः नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव रेतस्वाप्यायन्त्यापो रोमाणि औषधयस्तथा आकाशं खानिते पान्तु देहं तव वसुन्धरा वैश्वानरश्र पातु विष्णुस्तव पराक्रमं पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवो एता देहे विशेषेण तव नित्या हि देवताः एतस्त्वं सततं पान्तु दीर्घमायुरवाप्नुहि